विराटनगरं रम्यं गच्छमानो युधिष्ठिरः अस्तुवन्मनसा देवीं दुर्गां त्रिभुवनेश्वरीं यशोदागर्भसम्भूतां नारायणवरप्रियां नन्दगोपकुले जातां मङ्गलां कुलवर्धिनीं कंसविद्रावणकरीं अनुराणां क्षयङ्करीं शिलातट विनिक्षिप्ताम् आकाशं प्रतिगामिनीं वासुदेवस्य भगिनीं दिव्यमाला विभूषितां दिव्याम्बरधरां देवीं खड्गकेटकधारिणीम् तरणे पुण्ये ये स्मरन्ति सदा शिवां तान्वै तारयते पाप पङ्के गामविदुर्बलां स्तोतुं प्रचक्रमे भूयो विविधैः स्तोत्रसम्भवै आमन्त्र्य दर्शनाकाङ्क्षी राजा देवीं सहानुजः नमोऽस्तु वरदे कृष्णे कुमारी ब्रह्मचारिणी बालार्कसदृशाकारे पूर्णचन्द्रनिभानने चतुर्भुजे चतुर्वक्त्रे पीनश्रोणिपयोधरे मयूरपिञ्छवलये केयूराङ्गदधारिणी देवी यदा पद्मनारायण परिग्रह स्वरूपं ब्रह्मचर्यं च विसिदं तव केचरी कृष्णश्च विषमा कृष्ण संकर्षण समानना बिभ्रती विपुलौ बाहु चक्रध्वजा समृच्छयौ पात्री च पंकजी कंठी स्त्री विशुद्धा च या भुवि पाशं धनुर्मा चक्रं विविधान्यायुधानि च कुण्डलाभ्यां सम्पूर्णाभ्यां कर्णाभ्यां च विभूषिता चन्द्रविस्पर्धिना देवी मुखेन त्वं विराजसे विचित्रेण केशबन्धेन शोभिना भुजङ्गा भोगवासेन श्रोणीसूत्रेण राजता राजसे चावबद्धेन भोगेनेवेहमन्दरः द्वेजनासिकि पिञ्चाना मुच्चितेव विराजसे कौमारं व्रतमास्ताय त्रिदवं पावितं त्वया तेन त्वं स्तूयसे देवि त्रिदशैः पूजसेऽपि च त्रैलोक्या रक्षणार्थाय महिषासुरनाशिनी प्रसन्ना मे सुरज्येष्ठे दयां कुरु शिवा भवा त्वां विजया चैव संग्रामे च जयप्रदा मामापि विजयं देहि वरदा त्वं च साम्प्रतं विन्ये चैव नगश्रेष्ठे तं स्थानं हि शाश्वतं काली काली महाकाली श्रीधुमां शापसुप्रिये कृपानुयात्रा भूतैस्यं वरदा कामचारिणी भारावतारये च त्वां संस्मरिष्यन्ति मानवा प्रणमन्तिं च ये त्वाहि प्रभाते तु नरा भुवि न तेषां दुर्लभं किञ्चित् पुत्रतो धनतोऽपि न तारयसे दुर्गे तत्त्वं दुर्गा स्मृता जनैः कान्तारेष्ववसन्नानां मग्नानां च महानवे
दस्युभिर्वा निरुद्धानां त्वं गतिः परमानृणां जलप्रतरणे चैव कान्तारेष्वटवीषु च ये स्मरन्ति महादेवी न च सीदन्ति ते नराः त्वं कीर्तिश्रीर्धृतिसिद्धि श्रीर्विद्या सन्ततिर्मतिः सन्ध्या रात्रिप्रभा निद्रा ज्योत्स्ना कान्तिक्षमादया नृणां च बन्धनौ मोहं पुत्रनाशं धनक्षयम् व्याधिमृत्युं भयं चैव पूजिता नाशयिष्यसि सोऽहं राज्यात् परिभ्रष्टः शरणं त्वां प्रसन्नवान् प्रणतश्चायुधामूर्ध्ना तव देवी सुरेश्वरी त्राहि मां पद्मपत्राक्षी सच्चे सच्चा भवस्वना शरणं भव मे दुर्गे शरण्ये भक्तवत्सले एवं स्तुता हि सा देवी दर्शयामास पाण्डवम् उपगम्य तु राजाना मिदं वचनमब्रवीत् शृण राजान् महाबाहो मदीयं वचनं प्रभो भविष्यत चिरादेव संग्रामे विजयस्तव मम प्रसादनित्यच्च हत्वा कौरववाहिनीं राज्यं निष्कण्टकं कृत्वा भोक्ष्यसे मेदिनीं पुनः भातृभिः सहितो राजन् प्रीतिं प्राप्यसि पुष्कलां मत्प्रसादाच्च ते सौख्यमारोग्यं च भविष्यति ये च संकीर्तयिष्यन्ति लोके विगता कल्मषाः तेषां तुष्टा प्रदस्यामि राज्यमायुर्वपुःसुतं प्रवासे नगरे चापि संग्रामे शत्रुसङ्कटे दुर्गकान्तारे गहने जलदौ गिरौ ये स्मरिष्यन्ति मां राजन् यदाहं भवता स्मृता न तेषं दुर्लभं किञ्चिदस्मिन् लोके भविष्यति य इदं परमं स्तोत्रं शृणुयाद्वा पठेत वा तस्य सर्वाणि कार्याणि सिद्धिं यास्यन्ति पाण्डवा मत्प्रसादच्च वः सर्वान् विराटानगरे स्थितान् न प्रज्ञास्यन्ति कुरवो नरा वा तन्निवासनः इत्युक्ता वरदा देवी युधिष्ठिरमरिन्दमौ रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरधीयता विराटनगरं रम्यं गच्छमानो युधिष्ठिरः अस्तुवन्मनसा देवीं दुर्गां त्रिभुवनेश्वरीं यशोदागर्भसम्भूतां नारायणवरप्रियां नन्दगोपकुले जातां मङ्गलां कुलवर्धिनीं कंसविद्रावणकरीम् अनुराणां क्षयङ्करीं शिलातटविनिक्षिप्ताम् आकाशं प्रतिगामिनीं वासुदेवस्य भगिनीं दिव्यमाला विभूषितां दिव्याम्बरधरां देवीं खड्गकेटकधारिणीम् तरणे पुण्ये ये स्मरन्ति सदा शिवां तान्मयि तारयते पाप पङ्के गामविदुर्बलां स्तोतुं प्रचक्रमे भूयो विविध
विविधै स्तोत्रसम्भवै आमन्त्र्य दर्शनकाङ्क्षि राजा देवीं सहानुजः नमोऽस्तु वरदे कृष्णे कुमारी ब्रह्मचारिणी बालार्कसदृशाकारे पूर्णचन्द्र निभानने चतुर्भुजे चतुर्वक्त्रे पीनश्रोणिपयोधरे मयूरपिञ्छवलये केयूराङ्गदधारिणी देवी यदा पद्मनारायण परिग्रह स्वरूपं ब्रह्मचर्यं च विसिदं तव केचरी कृष्णश्च विषमा कृष्ण संकर्षण समानना बिभ्रती विपुलौ बाहु चक्रध्वजा समृच्छयौ पात्री च पंकजी घंटि स्त्री विशुद्धा च या भुवि पाशं धनुर्माचक्रं विविधान्यायुधानि च कुण्डलाभ्यां सम्पूर्णाभ्यां कर्णाभ्यां च विभूषिता चन्द्रविस्पर्धिना देवी मुखेन त्वं विराजसे विचित्रेण केशबन्धेन शोभिना भुजङ्गा भोगवासेन श्रोणीसूत्रेण राजता राजसे चावबद्धेन भोगेने वेहमन्दरः द्वेजनासिकि पिञ्चाना मुच्चितेव विराजसे कौमारं व्रतमास्ताय त्रिदवं पावितं त्वया तेन त्वं स्तूयसे देवि त्रिदशैः पूजसेऽपि च त्रैलोक्या रक्षणार्थाय महिषासुरनाशिनी प्रसन्ना मे सुरज्येष्ठे दयां कुरु शिवा भवा त्वां विजया चैव संग्रामे च जयप्रदा मामापि विजयं देहि वरदा त्वं च साम्प्रतं विन्ये चैव नगश्रेष्ठे तं स्थानं हि शाश्वतं काली काली महाकाली श्रीधुमां च पशुप्रिये कृपानुयात्रा भूतैस्यं वरदा कामचारिणी भारावतारये च त्वां संस्मरिष्यन्ति मानवा प्रणमन्तिं च ये त्वाहि प्रभाते तु नरा भुवि न तेषां दुर्लभं किञ्चित् पुत्रतो धनतोऽपि न तारयसे दुर्गे तत्त्वं दुर्गा स्मृता जनैः कान्तारेष्ववसन्नानां मग्नानां च महानवे दस्युभिर्वानिरुद्धानां त्वं गतिः परमानृणां जलप्रतरणे चैव कान्तारेष्वटवीषु च ये स्मरन्ति महादेवी न च सीदन्ति ते नराः त्वं कीर्तिश्रीर्धृतिसिद्धि विद्या सन्ततिर्मतिः सन्ध्या रात्रिप्रभा निद्रा ज्योत्स्नाकान्तिक्षमादया नृणां च बन्धनं मोहं पुत्रनाशं धनक्षयम् पूजिता नाशयिष्यसि सोऽहं राज्यात् परिभ्रष्टः शरणं त्वां प्रसन्नवान् प्रणतश्चायुधमूर्ध्ना तव देवी सुरेश्वरी त्राहि मां पद्मपत्राक्षी सच्चे सच्चा भवस्वना शरणं
भव मे दुर्गे शरण्ये भक्तवत्सले एवं स्तुता हि सा देवी दर्शयामास पाण्डवम् उपगम्य तु राजानामिदं वचनमब्रवीत् शृण राजान् महाबाहो मदीयं वचनं प्रभो भविष्यतचिरादेव सङ्ग्रामे विजयस्तव मम प्रसादनित्यच्च हत्वा कौरववाहिनीं राज्यं निष्कण्टकं कृत्वा भोक्ष्यसे मेदिनीं पुनः भातृभिः सहितो राजन् प्रीतिं प्राप्यसि पुष्कलां मत्प्रसादाच्च ते सौख्यमारोग्यं च भविष्यति ये च संकीर्तयिष्यन्ति लोके विगता कल्मषाः तेषां तुष्टा प्रदस्यामि राज्यमायुर्वपुःसुतं प्रवासे नगरे चापि संग्रामे शत्रुसङ्कटे दुर्गकान्तारे गहने जलदौ गिरौ ये स्मरिष्यन्ति मां राजन् यदाहं भवता स्मृता न तेषं दुर्लभं किञ्चिदस्मिन् लोके भविष्यति य इदं परमं स्तोत्रं शृणुयाद्वा पठेत वा तस्य सर्वाणि कार्याणि सिद्धिं यास्यन्ति पाण्डवा मत्प्रसादच्च वः सर्वान् विराटानगरे स्थितान् न प्रज्ञास्यन्ति कुरवो नरा वा तन्निवासनः इत्युक्ता वरदा देवी युधिष्ठिरमरिन्दमौ रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरधीयता।